अथ चन्द्रग्रहणपीडापरिहारकम् अष्टदिक्पालस्तोत्रम्। योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनः शक्रो ग्रहपीडां व्यपोहतु। मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूतामग्निः पीडां व्यपोहतु। यः कर्मसाक्षी जगतां धर्मो महिषवाहनः यमश्चन्द्रोपरागोत्थां ग्रहपीडां व्यपोहतु। रक्षो गणाधिपः साक्षी नीलाञ्जनसमप्रभः खड्गहस्तो निर्ऋतिश्च ग्रहपीडां व्यपोहतु। नागपाशधरो देवः सदा मकरवाहनः सजलाधिपतिर्देवो ग्रहपीडां व्यपोहतु।